पंचोत्तरशततमः सर्गः। दशग्रीवविघूर्णनं। स तेन तु तथा क्रोधात् काकुत्स्थेनार्दितोरणे रावणः समरश्लाघी महाक्रोधमुपागमत्। स दीप्तनयनो रोषाच्छापमायम्य वीर्यवान् अभ्यर्दयत्सु संक्रुद्धो राघवं परमाहवे। बाणाधारा सहस्रैः सतो यद इवाम्बरात् राघवं रावणो बाणैस्तटाकमिव पूरयत्। पूरितः शरजालेन धनुर्मुक्तेन संयुगे महागिरिरिवाकम्प्यः काकुत्स्थो न प्रकम्पते। स शरैः शरजालानि वारयन् समरे स्थितः गाभस्थीनिव सूर्यस्य प्रतिजग्राहवीर्यवान्। तातः शरसहस्राणि क्षिप्रहस्तो निशाचरः निजघानोरसि क्रुद्धो राघवस्य महात्मनः। स शोणितसमादिग्धः समरे लक्ष्मणाग्रजः दृष्टः फुल्ल इवारण्ये सुमहान् किंशुकद्रुमः। शराभिघातसंरब्धः सोऽपि जग्राहसायकान् काकुत्स्थः सुमहातेजा युगान्तादित्यतेजसः। ततोऽन्योन्यं सुसंरब्धा बुभौ तौ रावणौ शरान्धकारे समरे नोपालक्ष्ययतान् तदा। ततः क्रोधसमाविष्टो रामो दशरथात्मजः उवाच रावणं वीरा प्रहस्य परुषं वचः। मम भार्या जनस्थानादज्ञानाद् राक्षसाधमा हृता ते व्यवसायस्मास्तात्त्वं नासि वीर्यवान्। मया विरहितां दीनामर्तमानां महावने वैदेहीं प्रसवं हत्वा शूरोऽहमिति मन्यसे। स्त्रीषु शूरविनाथाषु परताराभिमर्शका कृत्वा का पुरुषं कर्म शूरोऽहमिति मन्यसे। भिन्नमर्यादनिर्लज्ज चारित्रेष्वनवस्थिता दर्पान् मृत्युमुपादाय शूरोऽहमिति मन्यसे। शूरेण धनदभ्रात्रा बलैः समुदितेन च श्लाघनीयं यशस्यञ्च कृतं कर्म महत्त्वया। उत्सेकेनाभिपन्नस्य गर्हितस्याहितस्य च कर्मणः प्राप्नुहीदानीं तस्माद्य सुमहत्फलं। शूरोऽहमिति चात्मानमवगच्छसि दुर्मते नैव लज्जास्ति ते सीतां चोरवद्व्यपकर्षतः। यदि मत्सन्निधौ सीता धर्षिता स्यात्त्वया बलात् भ्रातरन्तु खरं पश्येस्तदा मत्सायकैर्हतः। दृष्ट्यासि मम दुष्टान्तश्चक्षुर्विषयमागतः अद्य त्वां सायकैस्तीक्ष्णैर्नयामि यमसादनम्। आद्यते मच्छरैश्चिन्नं शिरोज्ज्वलितकुण्डलं क्रव्यादा व्यापकर्षन्तो विकीर्णं रणपांशुषो। निपत्योरसि क्रुद्धास्ते क्षितौ क्षिप्तस्य रावण पिबन्तु रुधिरं तोर्षाच्छरशल्यान्तरोत्थितम्। आद्यमद्भाणभिन्नस्य कृतासोः पतितस्य ते कर्षन्त्वान्त्राणि पतगा गुरुत्मन्त इवोरगान्। इत्येवं सम्मदन्वीरो रामः शत्रुनिवर्षणः राक्षसेन्द्रं समीपस्थं शरवर्षैरवाकिरत्। बभूवद्विगणं वीर्यं बलं हर्षश्च संयुगे रामस्यास्त्रबलञ्चैव शत्रोर्निधनकाङ्क्षिणः। प्रादुर्बभूवरस्त्राणि सर्वाणि विदितात्मनः प्रहर्षाच्च महातेजाः शीघ्रहस्ततरोऽभवत्। शुभान्येतानि चिह्नानि विज्ञायात्मगतानि सह भूय एवार्दयद्रामो रावणं राक्षसान्तकत्। हरीणां चाश्मनिकरैः शरवर्षैश्च राघवात् हन्यमानो दशग्रीवो विघूर्णहृदयो भवत्। यदा च शस्त्रं नारेभे न व्यकर्षच्छरासनं नास्य प्रत्यकरोद्वीर्यं विक्लवेनान्तरात्मना। क्षिप्ताश्चापि शरास्तेन शस्त्राणि विविधानि च न रणार्थाय वर्षन्ते मृत्युकालेऽभिवर्ततः। सूतस्तु रथनेत्यास्य तदवस्थं समीक्ष्य तं शनैर्युद्धादसम्भ्रान्तो रथं तस्यापवाहयत्। रामबाणविभिन्नाङ्गो रावणो राक्षसेश्वरः निरस्तविक्रमः सङ्ख्ये श्रान्तः पपातसः। सूतस्तु व्यथितं बाणैः सन्दनस्थं निरीक्ष्यतं तस्माद् रावणतपोवाह रावणं हतपौरुषं। रथं च तस्याथ जवेन सारथिः निवार्य भीमं ज्वलदस्वनं तदा जगामभीत्या समरन् महीपतिं निरस्तवीर्यं पतितं समीक्ष्य। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्यकाण्डे दशरथविघूर्णनं नाम पंचोत्तरशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।